श्री दुर्गायै नमः। ओम श्री दुर्गायै नमः। प्रथमोऽध्यायः विनियोगः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेद स्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः ध्यानम्। ओम खड्गं चक्र गदेषु चाप परिगान् शूलम्बुशुण्डीं शिरः। ओम खड्गं चक्र गदेषु चाप परिगान् शूलम्बुशुण्डीं शिरः। शङ्खं सन्दधतीं करे स्त्रीनयनां सर्वाङ्गभूषावृताम्। नीलास्मद्युतिमास्य पाद्यदशकाम् सेवे महाकालिका यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। खड्गं चक्र गदेषु चाप परिघान् शूलम्बुशुण्डीं शिरः। शङ्खं सन्दधतीं करे स्त्रीनयनां सर्वाङ्गभूषावृताम्। नीलास्मद्युतिमास्य पाद्यदशकां सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। नीलास्मद्युतिमास्य पाददशकाम् सेवे महाकालिका यामस्तौत्स्वपितो हरौ कमलजो हन्तुं मधुं कैटभम्। ओम नमः चंडिकायै। ओम नमः चंडिकायै। ओम ऐं मार्कण्डेय उवाच। सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिम् विस्तराद्गदतो मम। सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामये तदुत्पत्तिम् विस्तराद्गदतो मम। महामायानुभावेन यथा मन्वन्तराधिपः महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरभे
सावर्णिस्तनयोरवे सावर्णिस्तनयोरवे महामायानुभावेन यथा मनवन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवे महामायानुभावेन यथा मनवन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवे स को ह्रस्व रखना स बभूव महाभागः महाभागा बोलिए फिर से महामायानुभावेन यथा मनवन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवे स्वारोचिषिन्तरे पूर्वम् स्वारोचिषे अन्तरे पूर्वम् स्वारोचिषेन्तरे पूर्वम् स्वारोचिषे अन्तरे पूर्वम् चैत्रवंश समुद्भवः चैत्रवंश समुद्भवः चैत्रवंश समुद्भवः चैत्रवंश समुद्भवः स्वारोचिषेन्तरे पूर्वम् चैत्रवंश समुद्भवः स्वारोचिषे अन्तरे पूर्वम् चैत्रवंश समुद्भवः सुरथो नाम राजाभूत् सुरथो नाम राजाभूत् सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले समस्ते क्षितिमण्डले समस्ते क्षितिमण्डले सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले स्वारोचिषन्तरे पूर्वं चैत्रवंश समुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले स्वारोचिषे अन्तरे पूर्वं चैत्रवंश समुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पाल्यतः सम्यक् तस्य पाल्यतः सम्यक् तस्य पाल्यतः सम्यक् तस्य पाल्यतः सम्यक् प्रजाः पुत्रानिवौरसान् प्रजापुत्रान् निवौरसान् प्रजापुत्रान् निवौरसान् तस्य पाल्यतः सम्यक् प्रजाः पुत्रानिवौरसान् तस्य पाल्यतः सम्यक् प्रजापुत्रान् निवौरसान् बभूव सत्रभो भूपाः कोला विध्वंसिनस्तदा बभूव सत्रभो भूपाः कोला विध्वंसिनस्तदा तस्य पाल्यतः सम्यक् प्रजाः पुत्रानिवौरसान् बभूव सत्रभो भूपाः कोला विध्वंसिनस्तदा तस्य पाल्यतः सम्यक् प्रजापुत्रान् निवौरसान् बभूव सत्रभो भूपाः कोला विध्वंसिनस्तदा